श्री दुर्गा महालक्ष्मी प्रीयताम् इष्टदेवताः प्रीयताम् कुलदेवताः प्रीयताम् शकुननिमित्तस्वप्ना शिवा भवन्तु आयुषोऽभिवृद्धिरस्तु आयुषोऽभिवृद्धिरस्तु शिवगं शिवमस्तु सर्वग्रहसग्रस्थित्यमस्तु सत्या एता आशिचः सन्तु बहिर्देशे अरिष्टनिरसनमस्तु यत्किञ्चित् कलशोदकम् ईशान्ये निनीयात् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सकमा पुनातु फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगं कसकां यज्ञयज्ञं गच्छ यज्ञपतिं गच्छ स्वायोनिं गच्छ स्वाकैकते यज्ञो यज्ञपते सकसूक्तवाकः सुवीरः स्वाहा।